श्री गुरुभ्यो नमः ॐ तत्सत् ॐ एकदन्तं महाकायं लंबोदरं गजाननं विघ्नविनाशकं देवं हेरंबं प्रणमाम्यहम् ॐ ऐं श्री गुरुवे नमः ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुरेव परं ब्रह्म तस्मै श्री गुरवे नमः मन्नथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः अथ मायापंचकम् निरुपमनित्यनिरंशकेऽप्यखण्डे मैचिती चिति सर्वविकल्पनादिशून्ये घटयति जगदीश जीवभेदं त्वघटितघटनापटीयसी माया श्रुतिशतनिगमान्तशोधकान् प्यहधनाधिनिदर्शनेन सद्य कलुषयति चतुष्पदाद्यभिन्ना न घटितघटनापटीयसीमाया सुखचिदखण्डविबोधमद्वितीयम् डियदनलादिभिनिर्मिते नियोज्य भ्रमयति भवसागरे नितान्तं त्वघटितघटना पटयसीमाया अपगतविगुणवर्णजातिभेदे सुखचीति विप्रवीडाद्यहङ्कृतिं च गेह मोहं गेहमोहत्वित घटना विधि मया हर विभेदमप्यखंडे वत विरचय्य बुधानपि प्रकाम भ्रमयति हरिहर भेदभा न घटिघटना सीमाया मया श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत् शङ्करभगवतः कृतौ मायापञ्चकम् सम्पूर्णम् ॐ तत्सत्